श्रीगणेशाय नमः। अथ श्रीकृष्णकृतं श्रीदुर्गा स्तोत्रम्। श्रीकृष्ण उवाच। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी तेजः स्वरूपा परमा भक्तानुग्रह विग्रहा सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया सर्वज्ञा सर्वतो भद्रा सर्वमंगलमंगला सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया क्षुतशान्तिः शान्तिरीशा कान्तिस्तुष्टिश्च शाश्वती श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह प्रीतिरूपा पुण्यवतां पापिनां कलहाङ्कुरा शश्वत्कर्ममयी शक्तिः सर्वदा सर्वजीविनां देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी हिताय सर्वदेवानां सर्वासुरविनाशिनी योगिनिद्रा योगरूपा योगदात्री च योगिनां सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी माहेश्वरी च ब्रह्माणि विष्णुमाया च वैष्णवी भद्रदा भद्रकाली च सर्वलोकभयङ्करी ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा महायुद्धे महामारी दुष्टसंहाररूपिणी रक्षास्वरूपा शिष्टानां मातेव हितकारिणी वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा ब्रह्मण्यरूपा विप्राणां तपस्या च तपस्विनां विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने तथान्ते त्वं महामारी विश्वे विश्वैश्च पूजिते कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी दुरत्यया मे माया त्वं यया सम्मोहितं जगत् यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। अथ श्री दुर्गाष्टकम्। कात्यायनि महामाये खड्गबाणधनुर्धरे खड्गधारिणि चण्डी दुर्गा देवी नमोऽस्तु ते। वसुदेवसुते काली वासुदेव सहोदरी वसुंधरा श्रिये नन्दे दुर्गा देवी नमोऽस्तु ते। योगनिद्रे महानिद्रे योगमाये महेश्वरी योगसिद्धिकरी शुद्धे दुर्गा देवी नमोऽस्तु ते। शङ्खचक्रगदापाणे सारङ्ग्यायत बाहवे पीताम्बरधरे धन्ये दुर्गा देवी नमोऽस्तु ते। ऋगयजुस्सामथर्वाणश्चतुस्सामन्तलोकिनी ब्रह्मस्वरूपिणी ब्राह्मी दुर्गा देवी नमोऽस्तु ते। वृष्णीनां कुलसम्भूते विष्णुनाथ सहोदरी वृष्णिरूपधरे धन्ये दुर्गा देवी नमोऽस्तु ते। सर्वज्ञे सर्वगे सर्वे सर्वेशे सर्वसाक्षिणी सर्वामृतजटाभारे दुर्गा देवी नमोऽस्तु ते। अष्टबाहु महासत्त्वे अष्टमी नवमी प्रिये अट्टहास प्रिये भद्रे दुर्गा देवी नमोऽस्तु ते। दुर्गाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः सर्वकाममवाप्नोति दुर्गालोकं स गच्छति। श्री दुर्गा देव्यार्पणमस्तु। श्रीकृष्ण उवाच। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी तेजः स्वरूपा परमा भक्तानुग्रह विग्रहा सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया सर्वज्ञा सर्वतो भद्रा सर्वमंगलमंगला सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया क्षुतशान्तिः शान्तिरीशा कान्तिस्तुष्टिश्च शाश्वती श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह प्रीतिरूपा पुण्यवतां पापिनां कलहाङ्कुरा शश्वत्कर्ममयी शक्तिः सर्वदा सर्वजीविनां देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी हिताय सर्वदेवानां सर्वासुरविनाशिनी योगिनिद्रा योगरूपा योगदात्री च योगिनां सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी माहेश्वरी च ब्रह्माणि विष्णुमाया च वैष्णवी भद्रदा भद्रकाली च सर्वलोकभयङ्करी ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा महायुद्धे महामारी। दुष्टसंहाररूपिणी रक्षास्वरूपा शिष्टानां मातेव हितकारिणी वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा ब्रह्मण्यरूपा विप्राणां तपस्या च तपस्विनां विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने तथान्ते त्वं महामारी विश्वे विश्वैश्च पूजिते कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी दुरत्यया मे माया त्वं यया सम्मोहितं जगत् यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। अथ श्री दुर्गाष्टकम्। कात्यायनि महामाये खड्गबाणधनुर्धरे खड्गधारिणि चण्डी दुर्गा देवी नमोऽस्तु ते। वसुदेवसुते काली वासुदेव सहोदरी वसुंधरा श्रिये नन्दे दुर्गा देवी नमोऽस्तु ते। योगनिद्रे महानिद्रे योगमाये महेश्वरी योगसिद्धिकरी शुद्धे दुर्गा देवी नमोऽस्तु ते। शङ्खचक्रगदापाणे सारङ्ग्यायत बाहवे पीताम्बरधरे धन्ये दुर्गा देवी नमोऽस्तु ते। ऋगयजुस्सामथर्वाणश्चतुस्सामन्तलोकिनी ब्रह्मस्वरूपिणी ब्राह्मी दुर्गा देवी नमोऽस्तु ते। वृष्णीनां कुलसम्भूते विष्णुनाथ सहोदरी वृष्णिरूपधरे धन्ये दुर्गा देवी नमोऽस्तु ते। सर्वज्ञे सर्वगे सर्वे सर्वेशे सर्वसाक्षिणी सर्वामृतजटाभारे दुर्गा देवी नमोऽस्तु ते। अष्टबाहु महासत्त्वे अष्टमी नवमी प्रिये अट्टहास प्रिये भद्रे दुर्गा देवी नमोऽस्तु ते। दुर्गाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः सर्वकाममवाप्नोति दुर्गालोकं स गच्छति। श्री दुर्गा देव्यार्पणमस्तु। श्रीकृष्ण उवाच। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी तेजः स्वरूपा परमा भक्तानुग्रह विग्रहा सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया सर्वज्ञा सर्वतो भद्रा सर्वमंगलमंगला सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी। निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया। क्षुतशान्तिः शान्तिरीशा कान्तिस्तुष्टिश्च शाश्वती। श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। प्रीतिरूपा पुण्यवतां पापिनां कलहाङ्कुरा। शश्वत्कर्ममयी शक्तिः सर्वदा सर्वजीविनां। देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी। हिताय सर्वदेवानां सर्वासुरविनाशिनी। योगिनिद्रा योगरूपा योगदात्री च योगिनां। सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी। माहेश्वरी च ब्रह्माणि विष्णुमाया च वैष्णवी। भद्रदा भद्रकाली च सर्वलोकभयङ्करी। ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे। सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा। महायुद्धे महामारी दुष्टसंहाररूपिणी। रक्षास्वरूपा शिष्टानां मातेव हितकारिणी। वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा। ब्रह्मण्यरूपा विप्राणां तपस्या च तपस्विनां। विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां। मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां। राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी। सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने। तथान्ते त्वं महामारी विश्वे विश्वैश्च पूजिते। कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी। दुरत्यया मे माया त्वं यया सम्मोहितं जगत्। यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति। इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं। पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। अथ श्री दुर्गाष्टकम्। कात्यायनि महामाये खड्गबाणधनुर्धरे खड्गधारिणि चण्डी दुर्गा देवी नमोऽस्तु ते। वसुदेवसुते काली वासुदेव सहोदरी। वसुंधरा श्रिये नन्दे दुर्गा देवी नमोऽस्तु ते। योगनिद्रे महानिद्रे योगमाये महेश्वरी। योगसिद्धिकरी शुद्धे दुर्गा देवी नमोऽस्तु ते। शङ्खचक्रगदापाणे सारङ्ग्यायत बाहवे। पीताम्बरधरे धन्ये दुर्गा देवी नमोऽस्तु ते। ऋगयजुस्सामथर्वाणश्चतुस्सामन्तलोकिनी। ब्रह्मस्वरूपिणी ब्राह्मी दुर्गा देवी नमोऽस्तु ते। वृष्णीनां कुलसम्भूते विष्णुनाथ सहोदरी। वृष्णिरूपधरे धन्ये दुर्गा देवी नमोऽस्तु ते। सर्वज्ञे सर्वगे सर्वे सर्वेशे सर्वसाक्षिणी। सर्वामृतजटाभारे दुर्गा देवी नमोऽस्तु ते। अष्टबाहुमहासत्त्वे। अष्टमी नवमी प्रिये अट्टहास प्रिये भद्रे दुर्गा देवी नमोऽस्तु ते। दुर्गाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः सर्वकाममवाप्नोति दुर्गालोकं स गच्छति। श्री दुर्गा देव्यार्पणमस्तु। श्रीकृष्ण उवाच। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी तेजः स्वरूपा परमा भक्तानुग्रह विग्रहा सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया सर्वज्ञा सर्वतो भद्रा सर्वमंगलमंगला सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया क्षुतशान्तिः शान्तिरीशा कान्तिस्तुष्टिश्च शाश्वती श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह प्रीतिरूपा पुण्यवतां पापिनां कलहाङ्कुरा शश्वत्कर्ममयी शक्तिः सर्वदा सर्वजीविनां देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी हिताय सर्वदेवानां सर्वासुरविनाशिनी योगिनिद्रा योगरूपा योगदात्री च योगिनां सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी माहेश्वरी च ब्रह्माणि विष्णुमाया च वैष्णवी भद्रदा भद्रकाली च सर्वलोकभयङ्करी ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा महायुद्धे महामारी दुष्टसंहाररूपिणी रक्षास्वरूपा शिष्टानां मातेव हितकारिणी वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा ब्रह्मण्यरूपा विप्राणां तपस्या च तपस्विनां विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने तथान्ते त्वं महामारी विश्वे विश्वैश्च पूजिते कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी दुरत्यया मे माया त्वं यया सम्मोहितं जगत् यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं पूजाकाले पठेद्यो हि। सिद्धिर्भवति वाञ्छिता। अथ श्री दुर्गाष्टकम्। कात्यायनि महामाये खड्गबाणधनुर्धरे खड्गधारिणि चण्डी दुर्गा देवी नमोऽस्तु ते। वसुदेवसुते काली वासुदेव सहोदरी वसुंधरा श्रिये नन्दे दुर्गा देवी नमोऽस्तु ते। योगनिद्रे महानिद्रे योगमाये महेश्वरी योगसिद्धिकरी शुद्धे दुर्गा देवी नमोऽस्तु ते। शङ्खचक्रगदापाणे सारङ्ग्यायत बाहवे पीताम्बरधरे धन्ये दुर्गा देवी नमोऽस्तु ते। ऋगयजुस्सामथर्वाणश्चतुस्सामन्तलोकिनी ब्रह्मस्वरूपिणी ब्राह्मी दुर्गा देवी नमोऽस्तु ते। वृष्णीनां कुलसम्भूते विष्णुनाथ सहोदरी वृष्णिरूपधरे धन्ये दुर्गा देवी नमोऽस्तु ते। सर्वज्ञे सर्वगे सर्वे सर्वेशे सर्वसाक्षिणी सर्वामृतजटाभारे दुर्गा देवी नमोऽस्तु ते। अष्टबाहु महासत्त्वे अष्टमी नवमी प्रिये अट्टहास प्रिये भद्रे दुर्गा देवी नमोऽस्तु ते। दुर्गाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः सर्वकाममवाप्नोति दुर्गालोकं स गच्छति। श्री दुर्गा देव्यार्पणम्। श्रीकृष्ण उवाच। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी तेजः स्वरूपा परमा भक्तानुग्रह विग्रहा सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया सर्वज्ञा सर्वतो भद्रा सर्वमंगलमंगला सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया क्षुतशान्तिः शान्तिरीशा कान्तिस्तुष्टिश्च शाश्वती श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह प्रीतिरूपा पुण्यवतां पापिनां कलहाङ्कुरा शश्वत्कर्ममयी शक्तिः सर्वदा सर्वजीविनां देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी हिताय सर्वदेवानां सर्वासुरविनाशिनी योगिनिद्रा योगरूपा योगदात्री च योगिनां सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी माहेश्वरी च ब्रह्माणि विष्णुमाया च वैष्णवी भद्रदा भद्रकाली च सर्वलोकभयङ्करी ग्रामे ग्रामे ग्रामदेवी। गृहदेवी गृहे गृहे। सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा। महायुद्धे महामारी दुष्टसंहाररूपिणी। रक्षास्वरूपा शिष्टानां मातेव हितकारिणी। वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा। ब्रह्मण्यरूपा विप्राणां तपस्या च तपस्विनां। विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां। मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां। राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी। सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने। तथान्ते त्वं महामारी विश्वे विश्वैश्च पूजिते। कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी। दुरत्यया मे माया त्वं यया सम्मोहितं जगत्। यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति। इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं। पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। अथ श्री दुर्गाष्टकम्। कात्यायनि महामाये खड्गबाणधनुर्धरे खड्गधारिणि चण्डी दुर्गा देवी नमोऽस्तु ते। वसुदेवसुते काली वासुदेव सहोदरी। वसुंधरा श्रिये नन्दे दुर्गा देवी नमोऽस्तु ते। योगनिद्रे महानिद्रे योगमाये महेश्वरी। योगसिद्धिकरी शुद्धे दुर्गा देवी नमोऽस्तु ते। शङ्खचक्रगदापाणे सारङ्ग्यायत बाहवे। पीताम्बरधरे धन्ये दुर्गा देवी नमोऽस्तु ते। ऋगयजुस्सामथर्वाणश्चतुस्सामन्तलोकिनी। ब्रह्मस्वरूपिणी ब्राह्मी दुर्गा देवी नमोऽस्तु ते। वृष्णीनां कुलसम्भूते विष्णुनाथ सहोदरी। वृष्णिरूपधरे धन्ये दुर्गा देवी नमोऽस्तु ते। सर्वज्ञे सर्वगे सर्वे सर्वेशे सर्वसाक्षिणी। सर्वामृतजटाभारे दुर्गा देवी नमोऽस्तु ते। अष्टबाहु महासत्त्वे अष्टमी नवमी प्रिये। अट्टहास प्रिये भद्रे दुर्गा देवी नमोऽस्तु ते। दुर्गाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः। सर्वकाममवाप्नोति दुर्गालोकं स गच्छति। श्री दुर्गा देव्यार्पणम्। श्रीकृष्ण उवाच। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी। त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी। तेजः स्वरूपा परमा भक्तानुग्रह विग्रहा। सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा। सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया। सर्वज्ञा सर्वतो भद्रा सर्वमङ्गलमङ्गला। सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी। सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया क्षुतशान्तिः शान्तिरीशा कान्तिस्तुष्टिश्च शाश्वती श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह प्रीतिरूपा पुण्यवतां पापिनां कलहाङ्कुरा शश्वत्कर्ममयी शक्तिः सर्वदा सर्वजीविनां देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी हिताय सर्वदेवानां सर्वासुरविनाशिनी योगिनिद्रा योगरूपा योगदात्री च योगिनां सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी माहेश्वरी च ब्रह्माणि विष्णुमाया च वैष्णवी भद्रदा भद्रकाली च सर्वलोकभयङ्करी ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा महायुद्धे महामारी दुष्टसंहाररूपिणी रक्षास्वरूपा शिष्टानां मातेव हितकारिणी वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा ब्रह्मण्यरूपा विप्राणां तपस्या च तपस्विनां विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने तथान्ते त्वं महामारी विश्वे विश्वैश्च पूजिते कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी दुरत्यया मे माया त्वं यया सम्मोहितं जगत् यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। अथ श्री दुर्गाष्टकम्। कात्यायनि महामाये खड्गबाणधनुर्धरे खड्गधारिणि चण्डी दुर्गा देवी नमोऽस्तु ते। वसुदेवसुते काली वासुदेव सहोदरी वसुंधरा श्रिये नन्दे दुर्गा देवी नमोऽस्तु ते। योगनिद्रे महानिद्रे योगमाये महेश्वरी योगसिद्धिकरी शुद्धे दुर्गा देवी नमोऽस्तु ते। शङ्खचक्रगदापाणे सारङ्ग्यायत बाहवे पीताम्बरधरे धन्ये दुर्गा देवी नमोऽस्तु ते। ऋगयजुस्सामथर्वाणश्चतुस्सामन्तलोकिनी ब्रह्मस्वरूपिणी ब्राह्मी दुर्गा देवी नमोऽस्तु ते। वृष्णीनां कुलसम्भूते विष्णुनाथ सहोदरी वृष्णिरूपधरे धन्ये दुर्गा देवी नमोऽस्तु ते। सर्वज्ञे सर्वगे सर्वे सर्वेशे सर्वसाक्षिणी। सर्वामृतजटाभारे दुर्गादेवी नमोऽस्तु ते। अष्टबाहुमहासत्त्वे अष्टमी नवमी प्रिये अट्टहासप्रिये भद्रे दुर्गादेवी नमोऽस्तु ते। दुर्गाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः सर्वकाममवाप्नोति दुर्गालोकं स गच्छति। श्री दुर्गादेव्यार्पणम्। श्रीकृष्ण उवाच। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी तेजः स्वरूपा परमा भक्तानुग्रह विग्रहा सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया सर्वज्ञा सर्वतो भद्रा सर्वमंगलमंगला सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी। निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया क्षुतशान्तिः शान्तिरीशा कान्तिस्तुष्टिश्च शाश्वती श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह प्रीतिरूपा पुण्यवतां पापिनां कलहाङ्कुरा शश्वत्कर्ममयी शक्तिः सर्वदा सर्वजीविनां देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी हिताय सर्वदेवानां सर्वासुरविनाशिनी योगिनिद्रा योगरूपा योगदात्री च योगिनां सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी माहेश्वरी च ब्रह्माणि विष्णुमाया च वैष्णवी भद्रदा भद्रकाली च सर्वलोकभयङ्करी ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा महायुद्धे महामारी दुष्टसंहाररूपिणी रक्षास्वरूपा शिष्टानां मातेव हितकारिणी वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा ब्रह्मण्यरूपा विप्राणां तपस्या च तपस्विनां विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने तथान्ते त्वं महामारी विश्वे विश्वैश्च पूजिते कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी दुरत्यया मे माया त्वं यया सम्मोहितं जगत् यया मुग्धो हि विद्वांश्च। मोक्षमार्गं न पश्यति। इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं। पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। अथ श्री दुर्गाष्टकम्। कात्यायनि महामाये खड्गबाणधनुर्धरे खड्गधारिणि चण्डी दुर्गा देवी नमोऽस्तु ते। वसुदेवसुते काली वासुदेव सहोदरी वसुंधरा श्रिये नन्दे दुर्गा देवी नमोऽस्तु ते। योगनिद्रे महानिद्रे योगमाये महेश्वरी योगसिद्धिकरी शुद्धे दुर्गा देवी नमोऽस्तु ते। शङ्खचक्रगदापाणे सारङ्ग्यायत बाहवे पीताम्बरधरे धन्ये दुर्गा देवी नमोऽस्तु ते। ऋगयजुस्सामथर्वाणश्चतुस्सामन्तलोकिनी ब्रह्मस्वरूपिणी ब्राह्मी दुर्गा देवी नमोऽस्तु ते। वृष्णीनां कुलसम्भूते विष्णुनाथ सहोदरी वृष्णिरूपधरे धन्ये दुर्गा देवी नमोऽस्तु ते। सर्वज्ञे सर्वगे सर्वे सर्वेशे सर्वसाक्षिणी सर्वामृतजटाभारे दुर्गा देवी नमोऽस्तु ते। अष्टबाहु महासत्त्वे अष्टमी नवमी प्रिये अट्टहास प्रिये भद्रे दुर्गा देवी नमोऽस्तु ते। दुर्गाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः सर्वकाममवाप्नोति दुर्गालोकं स गच्छति। श्री दुर्गा देव्यार्पणम्। श्रीकृष्ण उवाच। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी तेजः स्वरूपा परमा भक्तानुग्रह विग्रहा सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया सर्वज्ञा सर्वतो भद्रा सर्वमंगलमंगला सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया क्षुतशान्तिः शान्तिरीशा कान्तिस्तुष्टिश्च शाश्वती श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह प्रीतिरूपा पुण्यवतां पापिनां कलहाङ्कुरा शश्वत्कर्ममयी शक्तिः सर्वदा सर्वजीविनां देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी हिताय सर्वदेवानां सर्वासुरविनाशिनी योगिनिद्रा योगरूपा योगदात्री च योगिनां सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी माहेश्वरी च ब्रह्माणि। विष्णुमाया च वैष्णवी भद्रदा भद्रकाली च सर्वलोकभयङ्करी। ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा। महायुद्धे महामारी दुष्टसंहाररूपिणी रक्षास्वरूपा शिष्टानां मातेव हितकारिणी। वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा। ब्रह्मण्यरूपा विप्राणां तपस्या च तपस्विनां विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां। मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी। सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने तथान्ते त्वं महामारी विश्वे विश्वैश्च पूजिते। कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी दुरत्यया मे माया त्वं यया सम्मोहितं जगत्। यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति। इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं। पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। अथ श्री दुर्गाष्टकम्। कात्यायनि महामाये खड्गबाणधनुर्धरे खड्गधारिणि चण्डी दुर्गा देवी नमोऽस्तु ते। वसुदेवसुते काली वासुदेव सहोदरी वसुंधरा श्रिये नन्दे दुर्गा देवी नमोऽस्तु ते। योगनिद्रे महानिद्रे योगमाये महेश्वरी योगसिद्धिकरी शुद्धे दुर्गा देवी नमोऽस्तु ते। शङ्खचक्रगदापाणे सारङ्ग्यायत बाहवे पीताम्बरधरे धन्ये दुर्गा देवी नमोऽस्तु ते। ऋगयजुस्सामथर्वाणश्चतुस्सामन्तलोकिनी ब्रह्मस्वरूपिणी ब्राह्मी दुर्गा देवी नमोऽस्तु ते। वृष्णीनां कुलसम्भूते विष्णुनाथ सहोदरी वृष्णिरूपधरे धन्ये दुर्गा देवी नमोऽस्तु ते। सर्वज्ञे सर्वगे सर्वे सर्वेशे सर्वसाक्षिणी सर्वामृतजटाभारे दुर्गा देवी नमोऽस्तु ते। अष्टबाहु महासत्त्वे अष्टमी नवमी प्रिये अट्टहास प्रिये भद्रे दुर्गा देवी नमोऽस्तु ते। दुर्गाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः सर्वकाममवाप्नोति दुर्गालोकं स गच्छति। श्री दुर्गा देव्यार्पणम्। श्रीकृष्ण उवाच। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी तेजः स्वरूपा परमा भक्तानुग्रह विग्रहा सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया। सर्वज्ञा सर्वतो भद्रा सर्वमङ्गलमङ्गला सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी। निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया। क्षुतशान्तिः शान्तिरीशा कान्तिस्तुष्टिश्च शाश्वती श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह प्रीतिरूपा पुण्यवतां पापिनां कलहाङ्कुरा। शश्वत्कर्ममयी शक्तिः सर्वदा सर्वजीविनां देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी। हिताय सर्वदेवानां सर्वासुरविनाशिनी योगिनिद्रा योगरूपा योगदात्री च योगिनां। सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी माहेश्वरी च ब्रह्माणि विष्णुमाया च वैष्णवी। भद्रदा भद्रकाली च सर्वलोकभयङ्करी ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे। सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा। महायुद्धे महामारी दुष्टसंहाररूपिणी रक्षास्वरूपा शिष्टानां मातेव हितकारिणी। वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा। ब्रह्मण्यरूपा विप्राणां तपस्या च तपस्विनां विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां। मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी। सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने तथान्ते त्वं महामारी विश्वे विश्वैश्च पूजिते। कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी दुरत्यया मे माया त्वं यया सम्मोहितं जगत्। यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति। इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं। पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। अथ श्री दुर्गाष्टकम्। कात्यायनि महामाये खड्गबाणधनुर्धरे खड्गधारिणि चण्डी दुर्गा देवी नमोऽस्तु ते। वसुदेवसुते काली वासुदेव सहोदरी वसुंधरा श्रिये नन्दे दुर्गा देवी नमोऽस्तु ते। योगनिद्रे महानिद्रे योगमाये महेश्वरी योगसिद्धिकरी शुद्धे दुर्गा देवी नमोऽस्तु ते। शङ्खचक्रगदापाणे सारङ्ग्यायत बाहवे पीताम्बरधरे धन्ये दुर्गा देवी नमोऽस्तु ते। ऋगयजुस्सामथर्वाणश्चतुस्सामन्तलोकिनी ब्रह्मस्वरूपिणी ब्राह्मी दुर्गा देवी नमोऽस्तु ते। वृष्णीनां कुलसम्भूते विष्णुनाथ सहोदरी। वृष्णिरूपधरे धन्ये दुर्गा देवी नमोऽस्तु ते। सर्वज्ञे सर्वगे सर्वे सर्वेशे सर्वसाक्षिणी। सर्वामृतजटाभारे दुर्गा देवी नमोऽस्तु ते। अष्टबाहु महासत्त्वे अष्टमी नवमी प्रिये। अट्टहास प्रिये भद्रे दुर्गा देवी नमोऽस्तु ते। दुर्गाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः। सर्वकाममवाप्नोति दुर्गालोकं स गच्छति। श्री दुर्गा देव्यार्पणमस्तु।